महाकवि बाणभट्ट विरचितः कादम्बरीतः शुकनासोपदेशः मङ्गलाचरणं रजोजुषे जन्मनि सत्त्ववृत्तये स्थितौ प्रजानां प्रलये तमः स्पृशे अजाय सर्गस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मने नमः। एवं समतिक्रामत्सु केषुचित् दिवसेषु राजा चन्द्रापीडस्य यौवराज्याभिषेकं चिकीर्षुः प्रतिहारानुपकरण संभार संग्रहार्थ मादिदेश समुपस्थित यौवराज्याभिषेकञ्च तं कदाचित् दर्शनार्थ मागत मारूढ विनयमपि विनीततरमिच्छन् शुकनासः सविस्तरम् उवाच तात चन्द्रापीड विदित वेदितव्यस्याधीत सर्वशास्त्रस्य ते नाल्पमप्युपदेष्टव्यमस्ति केवलञ्च निसर्गत एवाभानुभेद्यं रत्नालोकोच्छेद्य मप्रदीपप्रभापनेयम् अतिगहनं तमो यौवनप्रभवम् अपरिणामोपशमो दारुणो लक्ष्मीमदः कष्टमनञ्जनवर्ति साध्यं परम् ऐश्वर्यतिमिरान्धत्वम् अशिशिरो पचारहार्योति तीव्रो दर्पदाहज्वरोष्मा सततं मूलमन्त्रशम्यो विषमो विषय विषास्वादमोहः नित्यं स्नानशौचबाध्यो बलवान् रागमलावलेपः अजस्त्रम् अक्षपावसानप्रबोधा घोरा च राज्य सुख सन्निपात निद्रा भवति इत्यतः विस्तरेणाभिधीयसे गर्भेश्वरत्वम् अभिनव यौवनत्वम् अप्रतिम रूपत्वम् अमानुषशक्तित्वम् चेति महतीयं खल्वनर्थ परंपरा सर्व अविनयानामेकैकमप्येषामायतनम् किमुत समवायः यौवनारम्भे च प्रायः शास्त्रजलप्रक्षालन निर्मलापि कालुष्यम् उपयाति बुद्धिः अनुज्झित धवलतापि सरागैव भवति यूनां दृष्टिः अपहरति च वात्येव शुष्कपत्रं समुद्भूतर्जो भ्रान्ति रति दूरमात्मेच्छया यौवन समये पुरुषं प्रकृतिः इंद्रिय हरिहारिणी च सततम् अति दूरन्तेयम् उपभोग मृगतृष्णिका नव यौवन कषायितात्मनश्च सलिलानिव तान्येव विषय स्वरूपाण्यास्वाद्यमानानि मधुरतराण्यापतन्ति मनसः नाशयति च दिङ्मोह इवोन्मार्गप्रवर्तकः पुरुषमत्यासङ्गो विषयेषु भवादृशा एव भवन्ति भाजनान्युपदेशानाम् अपगतमले हि मनसि स्फटिकमणाविव रजनीकर गभस्तयो विशन्ति सुखेनोपदेशगुणाः गुरुवचनम् अमलमपि सलिलमिव महदुपजनयति श्रवणस्थितं शूलं भव्यस्य इतरस्य तु कर्ण इव शङ्खाभरणमाननशोभासमुदयम् अधिकतरम् उपजनयति हरति च सकलमतिमलिनमप्यन्धकारमिव दोषजातं प्रदोषसमयनिशाकर इव गुरुपदेशः प्रशमहेतुर्वयः परिणाम इव पलितरूपेण शीर्षे च जालम् अमलीकुर्वन् गुणरूपेण तदेव परिणमयति।
अयमेव चानास्वादितविषयरसस्य ते काल उपदेशस्य कुसुम शर प्रहार जर्जरिते हि हृदि जलमिव गलत्युपदिष्टम्। अकारणं च भवति दुष्प्रकृतेरन्वयः श्रुतं वा विनयस्य। चन्दनप्रभवो न दहति किमनलः, किं वा प्रशमहेतुनापि न प्रचण्डतरी भवति बडवानलो वारिणा। गुरुपदेशश्च नाम पुरुषाणामखिलमलप्रक्षालनक्षमं जलं स्नानम् अनुपजातपलितादिवैरूप्यमजरं वृद्धत्वम् अनारोपितमेधोदोषं गुरुकरणम् असुवर्णविरचनम् अग्राम्यं कर्णाभरणम्। अतीतज्योतिरालोकः नोद्वेगकरः प्रजागरः विशेषेण राज्ञां विरला हि तेषाम् उपदेष्टारः। प्रतिशब्दक इव राजवचनम् अनुगच्छति जनो भयात् उद्यामदर्पश्वयथो स्थगित श्रवणविवराश्चोपदिश्यमानमपि ते न शृण्वन्ति। शृण्वन्तोऽपि च गज निमीलितेन अवधीरयन्तः खेदयन्ति हितोपदेशदायिनो गुरून् अहंकार दाह ज्वर मूर्छान्धकारिता विह्वला हि राजप्रकृतिः। अलिकाभिमानोन्मादकारिणी धनानि राज्य विषविकार तन्द्राप्रदा राजलक्ष्मीः। आलोकयत् तावत् कल्याणाभिनिवेशो लक्ष्मीमेव प्रथमम्। इयं हि सुभट खड्ग मंडलोत्पलवन विभ्रम भ्रमरी लक्ष्मीः क्षीरसागरात् पारिजात पल्लवेभ्यो रागम्। इंदु शकलादिकांत वक्रताम् उच्चैः श्रवसश्चञ्चलतां कालकूटान्मोह शक्तिं मदिरायां मदं कौस्तुभमणिरतिनैष्ठुर्यम् इत्येतानि सहवास परिचयवशाद् विरह विनोद चिह्नानि गृहीत्वेद्वोद्गता। न ह्येव विधम परम् अपरिचितमिह जगति किञ्चिदस्ति यथेयम् अनार्या। लब्धापि खलु दुःखेन परिपाल्यते दृढगुणपाशसन्दान् निष्पन्दीकृतापि नश्यति उद्याम दर्प भट सहस्त्रोल्लासित अशिलता पंजर विधृतापि अपक्रामति। मदजल दुर्दिनान्धकार गज घन घटा परिपालितापि प्रपलायते। न परिचयं रक्षति नाभिजनमीक्षते न रूपम् आलोकयते न कुलक्रमम् अनुवर्तते न शीलं पश्यति न वैदग्ध्यं गणयति न श्रुतमाकर्णयति न धर्मम् अनुरुध्यते न त्यागम् आद्रियते न विशेषज्ञतां विचारयति न चारं पालयति न सत्यम् अवबुध्यते न लक्षणं प्रमाणीकरोति। गन्धर्वनगरलेखेव पश्यत एव नश्यति अद्याप्यारूढ़ मंदर परिवर्ता वर्त भ्रांति जनित संस्कारेव परिभ्रमति। कमलिनी संचरण व्यतिकर लग्न नलिन नाल कंटक क्षतेव न क्वचिदपि निर्भर मा बधनाति पदम्। अति प्रयत्न विधृतापि परमेश्वर गृहेषु विविध गंध गज गंड मधुपानमत्तेव परिस्खलति। पारुष्यमिवोपशिक्षितुम् असिधारासु निवसति। विश्वरूपत्वमिव गृहीतुमाश्रिता नारायणमूर्तिम्। अप्रत्यय बहुला च दिवसान्त कमलमिव समुपचित मूलदण्ड कोशमण्डलमपि मुञ्चति भूभुजम्। लतेव विटपकानध्यारोहति गङ्गेव वसुजनन्यपि
तरंग बुद बुद चंचला। दिवस कर गतिरिव प्रकटित विविध संक्रांति। पाताल गुहेव तमो बहुला। हिडिंबेव भीम साहसैक हार्य हृदया। प्रावृडिवा चिरत द्युतिकारिणी। दुष्ट पिशाचीव दर्शिता नेक पुरुषोच्छ्राया। स्वल्प सत्वम् उन्मत्ति करोति। सरस्वती परिगृहीतम् ईर्ष्यैव न लिंगति। जनम गुणवन्तम् अपवित्रमिव न स्पृशति। उदार सत्वम् अमंगलम् इव न बहुमन्यते। सुजनम् अनिमित्तमिव न पश्यति। अभिजातम् अहिमिव लंघयति। शूरं कंटकमिव परिहरति। दातारं दुःस्वप्नमिव न स्मरति। विनीतं पातकिनमिव नोपसर्पति। मनस्विनम् उन्मत्तमिवोपहसति। परस्पर विरुद्धं चेन्द्रजालमिव दर्शयन्ति प्रकटयति जगति निजं चरितम्। तथा हि सततम् ऊष्माणम् आरोपयन्त्यपि जाड्यम् उपजनयति। उन्नतिमादधानामपि नीचस्वभावतामाविष्करोति। तोयराशिसम्भवापि तृष्णां संवर्धयति। ईश्वरतां दधानाप्य अशिव प्रकृतित्वम् आतनोति। बलोपचयम् आहरन्त्यपि लघिमानम् आपादयति। अमृत सहोदरापि कटुविपाका। विग्रहवत्यपि अप्रत्यक्षदर्शना। पुरुषोत्तमरतापि खल जनप्रिया। रेणुमयीव स्वच्छमपि कलुषीकरोति। यथा यथा चीयं चपला दीप्यते तथा तथा दीपशिखेव कज्जलमलिनमेव कर्म केवलम् उद्वमति। तथा हि इयं संवर्धनवारिधारा तृष्णा विषवल्लीनां व्याधगितिरिन्द्रिय मृगाणां। परामर्श धूमलेखा सच्चरित चित्राणां। विभ्रमशय्या मोह दीर्घ निद्राणां। निवास जीर्ण वल्भी धन मद पिशाचिकानां। तिमिरोद गतिः शास्त्र दृष्टि नाम पुरः पताका सर्वा विनयानाम्। उत्पत्ति निम्नगा क्रोधा वेगग्राहाणाम्। आपान भूमिर्विषय मधूनां। संगीतशाला भ्रुविकार नाट्यानाम्। आवासदरी दोषाशी विषाणानाम्। उत्सारण वेत्रलता सत्पुरुष व्यवहाराणाम्। अकाल प्राविड गुणकल हंसकानां। विसर्पण भूमिर्लोकापवाद विस्फोटकानां। प्रस्तावना कपट नाटकस्य कदलिका कामकरिणः। वध्यशाला साधुभावस्य राहुजिह्वा धर्मेन्दुमण्डलस्य। न हि तं पश्यामि यो ह्यपरिचितयानया न निर्भरम् उपगूढः। यो वा न विप्रलब्धः। नियतमियमालेख्य गतापि चलति। पुस्तमय्यपि इन्द्रजालमाचरति। उत्कीर्णापि विप्रलभते। श्रुताप्यभिसन्धत्ते चिन्तितापि वञ्चयति। एवं विधयापि चानया दुराचार्या कथमपि दैववशेन परिगृहीताः विक्लवा भवन्ति राजानः। सर्वा विनयाधिष्ठानतां च गच्छन्ति। तथा हि अभिषेक समय एव चैषां मंगल कलश जलैरिव प्रक्षाल्यते दाक्षिण्यम्।
अग्निकार्यधूमेनेव मलिनीक्रियते हृदयम्। पुरोहित कुशाग्र सम्मार्जनीभिरिव अपह्रियते क्षान्तिः। उष्णीषपट्ट बन्धेनेव अवच्छाद्यते जरागमनस्मरणम्। आतपत्रमण्डलेनेव अपवार्यते परलोकदर्शनम्। चामरपवनैरिव अपह्रियते सत्यवादिता। वेत्रदण्डैरिवोत्सार्यन्ते गुणाः। जय शब्द कलकलैरिव तिरस्क्रियन्ते साधुवादाः। ध्वज पट पल्लवैरिव परामृश्यते यशः। केचित् श्रमवश शिथिल शकुनिगल पुट चपलाभिः खद्योतोन्मेष मुहूर्त मनोहराभिर्मनस्वी जनगर्हिताभिः संपद्भिः प्रलोभ्यमानाः। धन लव लाभावलेप विस्मृत जन्मानो नेक दोषोपचितेन दुष्टासृजेव रागावेशेन वाद्यमानाः। विविध विषय ग्रास लालसैः पंचभिः अपि अनेक सहस्र संख्यैः इव इन्द्रियैरायास्यमानाः। प्रकृति चञ्चलतया लब्ध प्रसरेणै केनापि सहस्रता मिवोपगतेन मनसा आकुलीक्रियमाणा विह्वलताम् उपयान्ति। ग्रहैरिव गृह्यन्ते भूतैरिव अभिभूयन्ते मन्त्रैरिव आवेश्यन्ते सत्वैरिव अवष्टभ्यन्ते वायुनेव विडम्बयन्ते पिशाचैरिव ग्रस्यन्ते मदन शरैर्ममाहता इव मुखभङ्गसहस्राणि कुर्वते धनोष्मणा पच्यमाना इव विचेष्टन्ते गाढप्रहाराहता इवाङ्गानि न धारयन्ति कुलीरा इव तिर्यक् परिभ्रमन्ति अधर्मभग्नगतयः पंगव इव परेण संचार्यन्ते मृषावाद विषविपाक संजात मुख रोगा इवातिकृच्छ्रेण जल्पन्ति सप्तच्छद तरव इव कुसुम रजो विकारैः आसन्नवर्तिना शिरः शूलम् उत्पादयन्ति आसन्न मृत्यव इव बन्धुजनमपि नाभिजानन्ति उत्कुपितलोचना इव तेजस्विनो नेक्षन्ते कालदष्ट्रा इव महामन्त्रैरपि न प्रतिबुध्यन्ते जातुषाभरणानीव सोष्माणं न सहन्ते दुष्टवारणा इव महामान स्तंभ निश्चलीकृताः न गृह्णन्त्युपदेशम् तृष्णा विषमूर्छिताः कनकमयमिव सर्वं पश्यन्ति इषव इव पानवर्धिततैक्ष्ण्या परप्रेरिता विनाशयन्ति दूरस्थितान्यपि फलानीव दण्डविक्षेपैर्महाकुलानि शातयन्ति अकालकुसुमप्रसवा इव मनोहराकृतयोऽपि लोकविनाशहेतवः शमशानाग्नय इवाति रौद्रभूतयः तैमिरिका इवा दूरदर्शिनः उपसृष्टा इव क्षुद्राधिष्ठितभवनाः श्रूयमाणा अपि प्रेतपटः इवोद्वेजयन्ति चिन्त्यमाना अपि महापातकाध्यवसाया इवोपद्रवम् उपजनयन्ति अनुदिवसम् आपूर्यमाणाः पापेनेव अधमातमूर्तयो भवन्ति तदवस्थाश्च व्यसनशतं शर्व्यताम् उपगताः वल्मीकतृणाग्रावस्थिताः जलबिन्दव इव पतितमप्यातमानं नावगच्छन्ति अपरे तु स्वार्थनिष्पादनपरैर्धन पिशितग्रासगृद्धैरास्थाननलिनीबकैः द्यूतं
विनोद इति पर्दाराभिगमनं वैदग्ध्यमिति मृगयां शम इति पानं विलास इति प्रमत्ततां शौर्यमिति स्वादार परित्यागः अव्यसनीतेति गुरुवचनावधीर्णम् अपरप्रणेयत्वमिति अजितभृत्यतां सुखोपसेव्यत्वमिति नृत्यगीतवाद्यवेश्याभिसक्तिः रसिकतेति महापराधानकर्णनं महानुभावतेति परिभवसहत्वं क्षमेति स्वच्छन्दतां प्रभुत्वमिति देवावमाननं महासत्वतेति वन्दीजनख्यातिः यश इति तरलताम् उत्साह इति अविशेषज्ञताम् अपक्षपातित्वमिति दोषानपि गुणपक्षम् अध्यारोपयद्भिरन्तः स्वयमपि विहसद्भिः प्रतारणकुशलैर्धूतैः अमानुषोचिताभिः स्तुतिभिः प्रतार्यमाणा वित्तमदमत्तचित्ता निश्चेतनतया तथैवेत्यात्मन्यरोपितालीकाभिमानाः मर्त्यधर्माणोऽपि दिव्यांशावतीर्णमिव सदैवतमिवाति मानुषमात्मानम् उत्प्रेक्ष्यमाणाः प्रारब्धदिव्योचित चेष्टानुभावाः सर्वजनस्योपहास्यताम् उपयान्ति आत्मविडम्बनाञ्चानुजीविना जनेन क्रियमाणम् अभिनन्दन्ति मनसा देवताध्यारोपण प्रतारणा सम्भूत संभावनोपहताश्चान्तः प्रविष्टापरभुजद्वयमीवात्मबाहुयुगलं संभावयन्ति त्वगन्तरित तृतीयलोचनं स्वललाटम् आशङ्कन्ते दर्शनप्रदानमप्यनुग्रहं गणयन्ति दृष्टिपातमप्युपकारपक्षे स्थापयन्ति सम्भाषणमपि संविभागमध्ये कुर्वन्ति आज्ञामपि वरप्रदानं मन्यन्ते स्पर्शमपि पावनम् आकलयन्ति मिथ्यामाहात्म्य गर्वनिर्भराश्च न प्रणमन्ति देवताभ्यः न पूजयन्ति द्विजातीन् न मानयन्ति मान्यान् नार्चयन्त्य अर्चनीयान् नाभिवादयन्त्य अभिवादनार्हान् नाभ्युत्तिष्ठन्ति गुरून् अनर्थकायासान्तरित विषयोपभोग सुख मित्युपहसन्ति विद्वज्जनम् जरा वैक्लव्य प्रलपितमिति पश्यन्ति वृद्धजनोपदेशम् आत्मप्रज्ञा परिभव इत्यसूयन्ति सचिवोपदेशाय कुप्यन्ति हितवादिने सर्वथा तमभिनन्दन्ति तमालपन्ति तं पार्श्वे कुर्वन्ति तं संवर्धयन्ति तेन सह सुखम् अवतिष्ठन्ते तस्मै ददति तं मित्रताम् उपजनयन्ति तस्य वचनं शृण्वन्ति तत्र वर्षन्ति तं बहुमन्यन्ते तमाप्तताम् आपादयन्ति यो हरनिशम् अनवरतम् उपरचिताञ्जलिर् अधिदैवतमिव विगतान्यकर्तव्यः स्तौति यो वा महात्म्यम् उद्भावयति किं वा तेषां साम्प्रतं येषाम् अतिनृशंसप्रायोपदेशनिर्घृणं कौटिल्यशास्त्रं प्रमाणम् अभिचारक्रिया क्रूरैकप्रकृतयः पुरोधसो गुरुवः पराभिसन्धान परामन्त्रण उपदेष्टारः नरपतिसहस्रभुक्तोञ्झितायां लक्ष्म्याम् आसक्तिः मरणात्मकेषु शास्त्रेष्वभियोगः सहज प्रेमार्ध हृदयानुरक्ता भ्रातर उच्छेद्याः तदेवं प्रायाति कुटिल कष्ट चेष्टा सहस्त्रदारुणे राजतन्त्रेऽस्मिन् महामोहान्धकारिणी च यौवने कुमार तथा प्रयतेथाः यथा नोपहस्यसे जनैः न निन्द्यसे साधुभिः न धिक्क्रियसे गुरुभिः नोपालभ्यसे सुहृद्भिः न शोच्यसे विद्वद्भिः
यथा च न प्रकाश्यसे विटैः न प्रतार्यसे अकुशलैः नास्वाद्यसे भुजङ्गैः नावलुप्यसे सेवकवृकैः न वञ्च्यसे धूर्तैः न प्रलोभ्यसे वनिताभिः न विडम्ब्यसे लक्ष्म्या न नर्त्यसे मदेन नोन्मत्तिक्रियसे मदनेन नाक्षिप्यसे विषयैः नावकृष्यसे रागेण नापहनीयसे सुखेन कामं भवान् प्रकृत्यैव धीरः पित्रा च महता प्रयत्नेन समारोपित संस्कारः तरल हृदयम् अप्रतिबुद्धं च मदयन्ति धनानि तथापि भवद्गुण संतोषो मामेवं मुखरीकृतवान् इदमेव च पुनः पुनराभिधीयसे विद्वांसमपि सचेतनमपि महासत्त्वमप्य अभिजातमपि धीरमपि प्रयत्नवन्तमपि पुरुषमियं दुर्विनीता खली करोति लक्ष्मीरिति सर्वथा कल्याणैः पित्रा क्रियमाणम् अनुभवतु भवान् नवयौवराज्याभिषेक मंगलम् कुल क्रमागताम् उद्वह पूर्व पुरुषैरूढां धुरम् अवनमय द्विषतां शिरांसि उन्नमय स्वबन्धुवर्गम् अभिषेकानन्तरं च प्रारब्ध दिग्विजयः परिभ्रमन् विजितामपि तव पित्रा सप्तद्वीपभूषणां पुनर्विजयस्व वसुन्धराम् अयं च ते कालः प्रतापम् आरोपयितुम् आरूढ प्रतापो हि राजा त्रैलोक्यदर्शीव सिद्धादेशो भवति इत्येतावद्विधायोपशशाम् उपशांत वचसि शुकनासे चंद्रापीडस्ताभिरूपदेशवाग्भिः प्रक्षालित इव उन्मीलित इव स्वच्छीकृत इव निर्मृष्ट इव अभिषिक्त इव अभिलिप्त इव अलंकृत इव पवित्रीकृत इव उद्भासित इव प्रीत हृदयो मुहूर्तं स्थित्वा स्वभवनम् आजगाम।